सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदं चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुराननम्। प्रियाः श्रोतारः नमस्कारः। अहं ऋचा झा कार्यक्रमस्योद्घोषिका हार्दिकं स्वागतं करोमि भवतां समेषाम् एतस्मिन् संस्कृतसाप्ताहिकी कार्यक्रमे। श्रोतारः आगच्छन्तु, अविलम्बेन एतस्य कार्यक्रमस्य प्रारम्भं कुर्मः वयं सुभाषितेन सह, यच्च प्रस्तौति मम सहयोगी दीपक सोलंकी। ये शुद्धवासना भूयो न जन्मानर्थभागिनः ज्ञातज्ञेयास्त उच्यन्ते जीवन मुक्ता महाधियः। अर्थात जो शुद्ध कामनाओं से युक्त हैं तथा जिनका जीवन अनर्थों से शून्य है और जिनकी ज्ञेयत्व ज्ञात है, अर्थात जो उन्हें करना है वे भलीभांति जानते हैं, वे महान बुद्धिमान व्यक्ति जीवन मुक्त कहलाते हैं। प्रिय मित्राणि, अग्रेसरामः सम्प्रति प्रसंग प्रभागं प्रति, यत्र सुमधुरस्वरेण गणेश पञ्चरत्नस्तोत्रं प्रस्तौति अस्मदीयः सहयोगी जतिन शर्मा। जय गणेश जय गणेश जय गणेश पाहि मां, जय गणेश जय गणेश जय गणेश रक्ष मां। जय गणेश जय गणेश जय गणेश पाहि मां, जय गणेश जय गणेश जय गणेश रक्ष मां। मुदाकरात् मोदकं सदा विमुक्तिसाधकं कलाधरावतं सकं विलासि लोकरक्षकम् अनायकैकनायकं विनाशिते वदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। जय गणेश जय गणेश जय गणेश पाहि मां, जय गणेश जय गणेश जय गणेश रक्ष मां। जय गणेश जय गणेश जय गणेश पाहि मां, जय गणेश जय गणेश जय गणेश रक्ष मां। न तेतरातिभीकरं न वोदितार्कभास्वरं न मत्सुरारिनिर्जरं न तादिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। जय गणेश जय गणेश जय गणेश पाहि मां, जय गणेश जय गणेश जय गणेश रक्ष मां। जय गणेश जय गणेश जय गणेश पाहि मां, जय गणेश जय गणेश जय गणेश रक्ष मां। अयि श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः जागतिक वृत्तान्तः। साम्प्रतं साप्ताहिकी वार्ताः आदाय उपस्थिता अस्ति अस्मदीया सहयोगिनी मुदिता वेतालः। प्रधानमन्त्री नरेन्द्र मोदी जापान चीनयोः यात्रायां वर्तते। तत्रासौ टोक्यो नगरे भारत जापानयोः 15 वार्षिक शिखर सम्मेलने भागमपि भजिष्यति। प्रधानमन्त्रिणः नरेन्द्र मोदिनः इयम् 8मी जापान यात्रा वर्तते। सरदार वल्लभभाई पटेल वर्यस्य आदिवासीनाम् आदर्शभूतस्य बिरसा मुण्डा इत्यस्य च सार्धैकशततमीं जयन्तीम् अथ अटल बिहारी वाजपेयी वर्यस्य जन्मशताब्दीं च आचरितुं सर्वकारेण 3 उच्चस्तरीय समितयः संगठिताः। अशेषे हि देशे गणेश चतुर्थी महोत्सवः श्रद्धया हर्षोल्लासेन च समाचर्यमाणः अस्ति। बुधवासरात् 10 दिनानि यावत् समाचर्यमाणस्य एतस्य उत्सवस्य अयं समारम्भसूचकः दिवसः विनायक चतुर्थी नाम्ना, गणेश उत्सव नाम्ना च अनुष्ठीयते। धन्यवादः।
अयि संस्कृतसेवारताः प्रियाः श्रोतारः, साप्ताहिकी वार्तानन्तरम् अधुना क्रमो वर्तते ज्ञानविज्ञानप्रभागस्य, यत्र अद्य अस्माभिः साकं संवादाय उपस्थितो अस्ति अस्माकं सहयोगिना सुरेशचन्द्रशर्मणा सह श्रीलालबहादुरशास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य शोध संकाय प्रमुखः प्रोफेसर शिवशङ्कर मिश्रवर्यः। नमो नमः। साप्ताहिक्याः प्रभागेऽस्मिन् सर्वेषां श्रोतृवर्याणां स्वागतम्। मित्राणि, अतीव हर्षस्य विषयः यत् विद्यावारिधि विद्यानिधि सम्बद्धेभ्यः संस्कृत शोध संलग्नेभ्यः शोध निर्देशक विशिष्टाः दिल्लीस्थस्य श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य शोध संकाय प्रमुखाः प्रोफेसर शिवशङ्कर मिश्रवर्याः अद्य अस्माभिः सह संवादाय आकाशवाण्यां समुपस्थिताः सन्ति। मिश्रवर्याणां हर्षातिरेक अभिनन्दनवचोभिः आकाशवाणी पक्षतः अहं सुरेश चन्द्र शर्मा हार्दिकम् अभिनन्दनं स्वागतं च करोमि। महोदयाः, संवाद प्रभागस्य प्रथमे अंशे प्रश्नः यत् संस्कृत भाषा सम्बद्धाः ये शोध विषयाः भवन्ति तत् कथं शोध रूपेण चिह्नीक्रियन्ते अथ तत्र केन प्रकारेण शोध विषयाः अनुसन्धानाय चयनिताः भवन्ति इति विषये औत्सुक्यभावेन अस्माकं श्रोतारः ज्ञातुमिच्छामः। सुरेश शर्मा महोदयः, भवतः अयं प्रश्नः अत्यन्तं प्रासङ्गिकः। यदा शोधछात्राः सर्वप्रथमं शोधकार्याय प्रवृत्ताः भवन्ति स्नातकोत्तरपरीक्षानन्तरं, तदा सर्वप्रथमं तेषां पुरतः इयमेव समस्या समायाति यत् कं विषयम् उद्दिश्य शोधकार्यं करणीयम्। यतः के विषयाः पूर्वं शोधछात्रिभिः शोधकार्याय चिताः, के अवशिष्टाः, एतस्य निर्धारणं तावत् क्लिष्टं कार्यम्। एतदर्थं तावत् छात्राः सर्वप्रथमं किं कुर्वन्ति, विश्वविद्यालयेषु प्रकाशित कृतशोधकार्याणां प्रकाशिता या सूची भवति तां सूचीं विलोक्यपि ते एतत् निर्धारयितुं पारयन्ति यत् के विषयाः पूर्वं शोधछात्रिभिः स्वीकृताः, के च अवशिष्टाः। एवमेव तावत् विषयचयन प्रसङ्गे शोधगङ्गा माध्यमेनापि ते विषयस्य निर्धारणं कर्तुं पारयन्ति। एवमेव तावत् विषयानुसारं के विषयाः इदानीम् अवशिष्टाः, एतस्य निर्धारणार्थं ते तावत् पुस्तकालयेषु ग्रन्थालयेषु गत्वा तावत् विलोकयन्ति। विभिन्नेषु विश्वविद्यालयेषु शोधकार्याय प्रकाशिता या सूची अस्ति तां सूचीमपि ते विलोकयन्ति। एतदनन्तरं ते निर्धारणं कर्तुं पारयन्ति। वस्तुतः इदानीं तावत् विश्वविद्यालय अनुदान आयोगेन एषः नियमः निर्धारितः यत् प्लेगियरिजम तावत् कॉपी यत् कार्यं क्रियते तत् कार्यं लोकाय समाजाय उपयोगीभूतं न भवति। अतः शोधछात्रैः एतत् निर्धारणम् अवश्यं करणीयं यत् तेषां यत् कार्यम् अस्ति तत् मौलिकं कार्यम् अस्ति, तत्र कॉपी नास्ति। एतत् निर्धारणम् अत्यन्तम् आवश्यकम् अस्ति। अतः शोधछात्राः तावत् विषयचयन प्रसङ्गे एतत् अवश्यम् अवधेयम्। एवमेव तावत् इदानीं तावत् आवश्यकता अस्ति शोधकार्यस्य अन्तःशास्त्रीय विषयाणाम्। ये खलु भौतिक विज्ञान, रसायन विज्ञान, जीव विज्ञान, प्राणि विज्ञान प्रभृतयः वैज्ञानिक विषयाः सन्ति। तेषु विषयेषु संस्कृत विषयस्य कथं तावत् सम्बन्धः भवेत्, अथ च संस्कृत विषये वैज्ञानिकी या सामग्री विद्यते तस्याः सामग्र्याः कथं प्रकाशनं भवेत्, एतत् तावत् इदानीं चिन्तनम् अपेक्षितं भवति शोधछात्राणां कृते। यतः शोधछात्राः यदि किमपि नूतनं मौलिकं विषयं स्वीकरिष्यन्ति तदा तेषां कार्यमपि अत्यन्तं विशिष्टं लोकोपयोगीभूतं भविष्यति। एतदेव तावत् विषयचयनस्य तावत् सामान्यतः नियमः इदानीं दृश्यते। मिश्र महोदयाः, सम्प्रति प्रश्नः यत् शोधछात्राः विभिन्नान् विषयान् चित्वा कथं भवद्भिः अग्रिमकार्यसमाचरणाय निर्दिष्टाः भवन्ति, केन प्रकारेण यथा समयं भवद्भिः शोधानुसन्धानकार्याय निर्देशाः प्रदीयन्ते ज्ञातुमिच्छामः। भवताम् अयमपि प्रश्नः अत्यन्तं तावत् उपयोगीभूतः विद्यते। यतः शोधविषयस्य चयनानन्तरं तावत् शोधछात्रैः किं करणीयम्।
सर्वप्रथमं किं करणीयम् अस्ति यद् शोधविषयिणी या सामग्री विद्यते, शोधकार्याय अपेक्षिता या सामग्री विद्यते, तस्याः सामग्र्याः सङ्कलनं प्रथमं कार्यम्। यतः संस्कृतस्य वाङ्मयम् अत्यन्तं विपुलं विद्यते, अनेके ग्रन्थाः सन्ति, तेषु ग्रन्थेषु तस्य विषयस्य का सामग्री कस्मिन् ग्रन्थे विराजते तस्याः सामग्र्याः सर्वप्रथमम् अन्वेषणं करणीयं भवति। अन्वेषणानन्तरं तावत् तस्याः सामग्र्याः अध्ययनं क्रियते, पठनं क्रियते, तदनन्तरम् एतस्य निर्धारणं कर्तुं शक्यते यद् अत्र या सामग्री विद्यते सा सामग्री शोधकार्याय अस्माकं कृते कथम् उपयोगीभूताः। अतः प्रथमं चरणं विषयचयनानन्तरं शोधसामग्र्याः सङ्कलनम्। एतदनन्तरं तावत् यस्य विषयस्य ये विद्वांसः तत्र विद्यन्ते समस्तेषु राष्ट्रेषु, समस्ते तावत् देशे, तं समीपं गत्वा तावत् तस्य विषये यदि ज्ञानं क्रियते चेत् तदा तदपि शोधकार्याय उपयोगीभूतं भवति। शोधसामग्र्याः सङ्कलनार्थं न केवलं तावत् पुस्तकालयेषु गत्वा ग्रन्थानाम् अवलोकनमेव करणीयम्, अपि तु इदानीं तावत् इण्टर्नेट् माध्यमेनापि, कोशमाध्यमेनापि, अस्य आचार्याणां ज्ञानमाध्यमेनापि तावत् विषयस्य व्यवस्थापनं, विषयस्य तावत् सम्यक् रूपेण तस्य आलोडनं कर्तुं शक्यते। अतः शोधछात्राः, अनुसन्धातारः विषयचयनानन्तरं तावत् शोधसामग्र्याः सङ्कलनं कुर्वन्तु, अस्य तस्य वारं अध्ययनं कुर्वन्तु। अध्ययनानन्तरेण किं भवति, तत्र यद् विशिष्टं तथ्यं भवति तत् स्वयमेव समक्षं समायाति। अतः सर्वप्रथमं शोधकार्याय किम् उपयोगीभूतम् अस्ति सामग्री तथ्यं, तस्य सङ्कलनानन्तरं शोधकार्यं सम्पादनीयम्। यदि एवं क्रियते चेत् तर्हि भवतां शोधकार्यम् अत्यन्तं प्रामाणिकं, मौलिकं भविष्यति, लोकाय समाजाय उपयोगीभूतं भविष्यति इत्येव अहं चिन्तयामि। अस्तु आचार्यवर्याः, सम्प्रति आकाशवाण्याः श्रोतृवर्येभ्यः भवतां सन्देशः कः, अथ केन प्रकारेण शोधोपाधिभूषिताः अध्येतारः जीवने समाजे च आदर्शमयाः भवितुं शक्नुवन्ति इति विषये भवच्छ्रीमुखेन आशीर्वचांसि। अन्तिमोऽयं प्रश्नः अत्यन्तं प्रासङ्गिकः, यतः अद्य ये छात्राः शोधकार्याय संस्कृत, विशेषतः संस्कृतक्षेत्रे विद्यन्ते, ते मूलग्रन्थान् न पठन्ति। यदि मूलग्रन्थस्य अध्ययनं न करिष्यन्ति चेत् तर्हि तेषां शोधकार्यं विशिष्टं, मौलिकम् अथ च समाजाय उपयोगीभूतं न भविष्यति। अतः मम तावत् अयमेव सन्देशः शोधछात्राणां कृते यत् मूलग्रन्थान् पठन्तु। ये अस्माकं पूर्वजाः, अस्माकं ऋषयः, अस्माकम् आचार्याः यान् ग्रन्थान् विरचितवन्तः, तान् ग्रन्थान् वारं तेषां यदि अध्ययनं क्रियते चेत् तर्हि तेषु ग्रन्थेषु निहितं यत् उपयोगीभूतं ज्ञानं, यत् अत्यन्तं तावत् अपरिहार्यम्, आवश्यकं यत् ज्ञानम् अस्ति तस्य ज्ञानस्य स्वयमेव प्रकाशनं भविष्यति। अतः समेषां छात्राणां कृते मदीयः अयमेव सन्देशः यत् मूलग्रन्थान् अवश्यं पठन्तु। वेदस्य, वेदाङ्गस्य, सूत्राणाम् अथ च अन्ये विषयाः सन्ति, समस्तानां पुराणानां यदि वारं समस्तानां काव्यानां, गद्यग्रन्थानां, भाष्यानां यदि वारं अध्ययनं क्रियते तदा तत्र निहितं यद् विशिष्टं ज्ञानं तस्य ज्ञानस्य प्रकाशनं भविष्यति। तदपेक्षया यदि किमपि विशिष्टं करणीयम् अस्ति तदा पूर्वं यद् ज्ञानम् अस्माकं शास्त्रेषु निहितं तस्य ज्ञानस्य, तत्त्वस्य परिज्ञानं परमावश्यकम्। यदि पूर्वं यद् ज्ञानम् अस्ति तस्य ज्ञानस्य प्रकाशनम् अपि एकं कार्यं, परञ्च प्रकाशितस्य पूर्वज्ञानस्य तदपेक्षया यदि किमपि विशिष्टं, नवीनं, नूतनं ज्ञानं देयम् अस्ति तदा पूर्वं निर्धारितं यद् ज्ञानं तस्य ज्ञानं परमम् आवश्यकं प्रतिभाति मत्कृते, मद्दृष्ट्या। अतः अहं चिन्तयामि यत् शोधछात्राः, अनुसन्धातारः सर्वप्रथमं मूलग्रन्थान् वारं पठन्तु, वारं अभ्यासं कुर्वन्तु। शास्त्रेषु या कारिका विद्यते, शास्त्रेषु या पङ्क्तिः विद्यते, शास्त्रेषु ये श्लोकाः विद्यन्ते, शास्त्रेषु यद् गद्यं विद्यते तत्सर्वं यदि वारं पठन्ति चेत् तर्हि तद् अनन्तरं यदि शोधप्रबन्धस्य लेखनं करिष्यन्ति चेत् तर्हि तत् शोधप्रबन्धस्य लेखनम् उत्तमम्, उपयोगीभूतं, समाजाय तावद् उपयोगिकरं भविष्यति इत्येव अहं चिन्तयामि।
मान्यवर्याः एतस्मै संवादाय भवद्भिः स्वीयः बहुमूल्यसमयः कल्पितः आशीर्ज्ञानगङ्गा च श्रोतृवर्येभ्यः प्रवाहिता। तदर्थम् आकाशवाणी पक्षतः भवद्भ्यः पौनः पुन्येन हार्दाः धन्यवादाः, सादरं प्रणामाः। कार्यक्रमेऽस्मिन् उपस्थितेभ्यः सर्वेभ्यः श्रोतृजनेभ्यः हार्दिकं धन्यवादं विज्ञापयामि। नमो नमः, सादरं प्रणामाः। जयतु भारतं, जयतु संस्कृतम्। मन्येऽहं यत् संवादानेन भवन्तः सर्वे निश्चयमेव लाभान्वितं भविष्यन्ति। अयि सुरभारती समुपासकाः आगच्छन्तु संस्कृत दिग्दर्शन प्रभागे, यत्र लोके संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीया सहयोगिनी सुषमा कुमारी। केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री रघुनाथ कीर्ति परिसरस्य छात्रस्य शिवम सिंहस्य चयनम् इटली देशे लैटिन ग्रीक भाषे अधिगमनार्थं जातम्। तत्रत्य अकादम्याः विभिन्न प्रतियोगितानाम् आधारेण छात्रद्वयं चितः। हिमाचल प्रदेशीय केन्द्रीय संस्कृत विश्वविद्यालयीय वेद व्यास परिसरे एकस्याः 10 दिवसीय खगोलीय यन्त्र निर्माण कार्यशालायाः उद्घाटन समारोहः सञ्जातः। कार्यशालायाः मुख्यातिथि कर्णाटक प्रदेशीय महान् खगोल यन्त्रज्ञः गणितज्ञश्च श्रीमान वी शिवशंकर शास्त्री उपस्थितः आसीत्। उत्तराखण्डीय मुक्त विश्वविद्यालयस्य कुलपतिना प्रोफेसर दिनेश चंद्र लोहनी वर्येण केन्द्रीय संस्कृत विश्वविद्यालयीय श्री रघुनाथ कीर्ति परिसरस्य यात्रां विधाय अध्यापकैः साकं मेलनं विहितम्। केन्द्रीय संस्कृत विश्वविद्यालयस्य नेतृत्व एवं प्रबन्धन अध्ययनम् एवं अनुसन्धान केन्द्र द्वारा नेतृत्व एवं प्रबन्धन कार्यक्रमः एकः समायोजितः। अयि संस्कृत समाराधकाः अधुना कार्यक्रमस्य अग्रे बालवल्लरी प्रभागे बालानां सुखबोधाय आत्मानुरञ्जनाय च पुरुषोत्तम शर्मा प्रस्तौति एकां रुचिकरां कथाम्। नदीतटे एकस्मिन् जम्बूवृक्षे एकः रक्तमुखः वानरः प्रतिवसति स्म। सः जम्बूफलानि खादति स्म। नद्याः जले एकः मकरः तस्य मित्रम् आसीत्। एकदा मकरः स्वपत्न्यै जम्बूफलानि अददात्। मधुराणि जम्बूफलानि खादित्वा मकरी प्राह, मधुराणि फलानि खादित्वा वानरस्य हृदयं मधुरं भविष्यति, तर्हि आनय तस्य मित्रस्य हृदयं। मकरः तीरम् आगत्य वानरम् अवदत्, बन्धो तव भ्रातृजाया त्वां गृहे निमन्त्रयति। अहं त्वां पृष्ठे धृत्वा गृहं नेष्यामि। वानरः तथा अकरोत्। नदी मध्ये आनीय मकरः वानरम् अवदत्, मित्र, मम पत्नी तव मधुरं हृदयं खादितुम् इच्छति। हृदयं तु वृक्षस्य कोटरे निहितमस्ति। वानरः अवदत्, अतः मां तत्र नय, येन स्वहृदयम् आनीय स्वभ्रातृजायां तोषयामि। मूर्खः मकरः वानरं पुनः वृक्षसमीपम् अनयत्। वानरः उत्पुत्य वृक्षम् आरुह्य अवदत्, धिक्मूर्ख, त्वं मित्रेण सह विश्वासघातम् अकरोः। आवयोः मैत्री समाप्ता। प्रियाः श्रोतृवृन्दाः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतमिति, यस्मिन् प्रभागे मम सहयोगी ललितमोहन तिवारी श्रावयति संस्कृत हिन्दी कन्नड भाषासु कानिचन वाक्यानि। प्रथमं वाक्यमस्ति, अमृता प्रीतम पंजाबी भाषायाः प्रसिद्धा लेखिका आसीत्। अमृता प्रीतम पंजाबी भाषा की प्रसिद्ध लेखिका थीं। कन्नड़ भाषा में अमृता प्रीतम पंजाबी भाषया प्रसिद्धा लेखकियागिद्दरु। द्वितीयं वाक्यमस्ति, तस्याः जन्म पंजाब राज्यस्य गुजरांवाला जनपदे अभवत्। उनका जन्म पंजाब राज्य के गुजरांवाला जिले में हुआ था। कन्नड़ भाषा में ಅವರ ಜನ್ಮ ಪಂಜಾಬ್ ರಾಜ್ಯದ ಗುಜರಾವಾಲಾ ಗ್ರಾಮದಲ್ಲಿ ಆಯಿತು. ತೃತೀಯಂ ವಾಕ್ಯಮಸ್ತಿ, सा उपन्यास कविता आत्मकथा निबंधादिषु बहुषु साहित्यविधासु लेखनम अकरोत्। उन्होंने उपन्यास कविता आत्मकथा और निबंध आदि अनेक विधाओं में लेखन किया। कन्नड़ भाषा में ಅವರು ಉಪನ್ಯಾಸ ಕವಿತೆ ಆತ್ಮಕಥೆ ನಿಬಂಧ ಇತ್ಯಾದಿ ಸಾಹಿತ್ಯ ಪ್ರಕಾರಗಳಲ್ಲಿ ಲೇಖನಗಳನ್ನು ಬರೆದಿದ್ದಾರೆ.
अस्तु श्रोतारः, आगता अस्ति गमनवेला अधुना, किन्तु आगामि सप्ताहे पुनर्मिलिष्यामः इति अस्ति मे वचनम्। तावत्पर्यन्तं भवन्तः सर्वे स्वीय जिज्ञासां प्रतिपुष्टिप्रक्रियाम् अस्मभ्यं प्रेषितुं शक्नुवन्ति। अस्माकम् ईमेल सङ्केतो वर्तते NIGSanskrit@gmail.com इति। नमो नमः।